आगच्छति वा पश्यतु। सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरुनभिगतार्थांश्च निरन्तरमहं भजे। कुत्र आरब्धव्यम्? अथ प्रमेयादिविचारः। धर्मे वेदेन किं ज्ञातव्यम् इति यत् तत् प्रमेयम् इति उच्यते। तत्र वेदादिप्रमेयः अर्थः आदिशब्देन स्मृतिशिष्टाचारः अपि स्वीकर्तव्यः। पूर्वम् अस्माभिः इदानीमेव किञ्चित् कालात् पूर्वं पठितम्। तत्र वेदादिप्रमेयः अर्थः नाम पुरुषार्थः धर्मरूपः। सः त्रिविधः: क्रत्वर्थः, पुरुषार्थः, उभयार्थश्चेति। क्लेशो नास्ति? क्रत्वर्थः नाम क्रतोः अङ्गतया क्रियमाणं। पुरुषार्थः नाम पुरुषस्य कृते फलार्थं क्रियमाणम्। उभयार्थः नाम क्रत्वर्थोऽपि भवति पुरुषार्थोऽपि भवति। एवमस्ति। तत्र पश्यतु, प्रयाजादिकं केवलं क्रत्वर्थः, फलं तत्करणञ्च पुरुषार्थः। यथा स्वर्गादिः ज्योतिष्ठोमाश्च। प्रयाजयागः क्रियते, प्रयाजयागस्य अनुष्ठानं भवति। किमर्थं? क्रतोः साद्गुण्यार्थं। पश्यतु, प्रयाजयागः इति दर्शपूर्णमासयागस्य अङ्गभूतः यागः किल। दर्शपूर्णमासस्य अङ्गं, तस्य प्रयाजस्य किञ्चित् फलं नास्ति। दर्शपूर्णमासोपकारः एव प्रयाजस्य फलम्। अतः प्रयाजस्य फलं किमपि नास्ति, दर्शपूर्णमासस्य उपकारः जायते। दर्शपूर्णमासयागस्य फलम् अङ्गं भवति। अवगतं वा? अतः प्रयाजादिकं केवलं क्रत्वर्थः इति उच्यते। केवलं क्रत्वर्थः नाम क्रतोः कृते एव क्रियते। क्रतोः कृते एव प्रयाजः अनुष्ठीयते। भवति, किन्तु अङ्गं किं करोति? अङ्गस्य साक्षात् फलजननसामर्थ्यं नास्ति। புரியுறதா? அங்கம் பிரயாஜயாக, அதுக்கு பலன் உண்டா? தனியாக கிடையாது. தரிசபூர்ணமாச யாகத்துக்கு உண்டு. உண்டுன்னு சொன்னால் தனியாக உண்டா? இப்போ பிரயோஜனம் இல்லாமல் தரிசபூர்ண மாசத்தை பண்ணலாமா அப்படின்னு நீ கேட்ப. அது இல்லாமல் பண்ண முடியாது. ஆனால் பிரயோஜனம் என்ன பண்ணுறது? பலன் என்னமோ தரிசபூர்ண மாசத்தோட தான். फलं तावत् दर्शपूर्णमासयागस्यैव, किन्तु दर्शपूर्णमासेन फलम् उत्पादनीयम् इत्येतदर्थम् उपकारं करोति प्रयाजः। तर्हि फलं कस्य यागस्य? दर्शपूर्णमासस्य, प्रयाजस्य न भवति। अवगतं वा? प्रयाजादिकं केवलं क्रत्वर्थः, क्रतोः कृते एव अनुष्ठीयते इति क्रत्वर्थः। फलं तत्करणं च पुरुषार्थः। फलं स्वर्गादिकं, तत्करणं यागः दर्शपूर्णमासयागादिकं सर्वं पुरुषार्थः इति उच्यते। अवगतं वा? फलं तावत् कामः इति रीत्या धर्मार्थकाममोक्षः इति उच्यते खलु। कामशब्देन कामना विषयः उच्यते। कामना नाम इच्छा। इच्छायाः यः विषयः स्वर्गः, धनम् इत्यादिकं सर्वमपि पुरुषार्थः इति शब्देन उच्यते। कामः तत्र अन्तर्भवति। धर्मः सः पुरुषार्थः, सः द्विविधः। धर्मः इति यः पुरुषार्थः सः द्विविधः। कथम् इत्युक्तौ, पुरुषार्थस्य साधनम् इति कृत्वा पुरुषार्थो भवति धर्मः। ये कदाचित् मोक्षरूपपुरुषार्थस्य साधनम् इति कृत्वा अपि पुरुषार्थो भवति। एवं रीत्या यथा स्वर्गादिः ज्योतिष्ठोमादिश्च। दध्यादि तु उभयरूपं। दधि इत्यादि क्रत्वर्थोऽपि भवति पुरुषार्थोऽपि भवति। कुत्र कथं? दध्नाजुहुयादिति फल असंयुक्तवाक्येन क्रत्वर्थत्वात्। पश्यतु, दध्नाजुहोति इति वाक्ये फलं किम् इति न ज्ञायते। अवगतं वा? फल असंयुक्त, फलसंयोगः नास्ति, फलसम्बन्धः नास्ति यस्मिन् वाक्ये। अवगतं वा? तत्र दधि अग्निहोत्रसाधनतया विधीयते। अग्निहोत्र होमः क्रतुः भवति, तर्हि क्रत्वर्थः।
दध्नेन्द्रियकामस्य जुहुयात् इत्यनेन फलाय विधानात् पुरुषार्थत्वात्। दध्ना इन्द्रियकामस्य जुहुयादिति पुनः दधिरूपस्य द्रव्यस्य इन्द्रियम् इति फलं विधीयते। तर्हि फलार्थमपि विधीयते क्रत्वर्थमपि विधीयते दधि इति कृत्वा उभयार्थस्य उदाहरणं भवति। अवगतं वा? पश्यतु, दध्यादि तु उभयरूपं। दध्ना जुहुयादिति फल असंयुक्तवाक्ये वाक्येन क्रत्वर्थत्वात् दध्येन्द्रियकामस्य जुहुयात् इत्यनेन फलाय विधानात् पुरुषार्थत्वात्। तदुक्तम्। एकस्य तु उभयार्थत्वे संयोगपृथक्त्वम्। एकं सूत्रम्। एकस्य दध्नः उभयार्थत्वम्, इन्द्रियार्थत्वमपि अस्ति फलार्थत्वमपि अस्ति इति उभयार्थत्वे संयोगपृथक्त्वं प्रमाणम् इति तस्य सूत्रम्। संयोगः नाम विधिवाक्यं, तस्य पृथक्त्वं पृथक् एतदर्थमपि पृथक् वाक्यं वर्तते क्रत्वर्थम् इति बोधयितुं, दधि पुरुषार्थम् इति बोधयितुमपि पृथक् वाक्यं वर्तते इति कृत्वा संयोगपृथक्त्वन्यायेन संयोगपृथक्त्वमेव प्रमाणं तत्र उभयार्थत्वे। तदुक्तम्। एकस्य तु उभयार्थत्वे संयोगपृथक्त्वं। संयोगः वाक्यं, तस्य पृथक्त्वं भेदः, सः एकस्य उभयार्थत्वे नियामक इत्यर्थः। समाप्तम्। क्रत्वर्थे प्रयाजादौ क्रतुः प्रयोजकः, पुरुषार्थे फलं प्रयोजकं। प्रयोजकम् इत्युक्तौ यत् अनुष्ठापयति। इदं गवाक्षं किञ्चित् विधाय आगन्तुं शक्यते वा? क्रत्वर्थे प्रयाजादौ, प्रयाजादिस्थले क्रतुः अस्ति किल, क्रतुः सः प्रयोजकः। क्रत्वर्थे प्रयाजादौ क्रतुः प्रयोजकः। प्रयोजकः नाम अनुष्ठापयति इत्यर्थः। यद् अनुष्ठापयति तत् प्रयोजकम् इति शब्देन उच्यते। अवगतं वा? क्रत्वर्थे प्रयाजादौ क्रतुः प्रयोजकः, पुरुषार्थे फलं प्रयोजकं। पश्यतु, प्रयाजः किमर्थम् अनुष्ठीयते? दर्शपूर्णमासयागः क्रियते इति कृत्वा प्रयाजः अनुष्ठीयते। केवलं प्रयाजम् अद्य करिष्यामि इति सङ्कल्पं कृत्वा कश्चन न आरभते। दर्शपूर्णमासेन यक्ष्ये इति उक्त्वा सङ्कल्पं कृत्वा सः प्रयाजम् अनुतिष्ठति। अवगतं वा? तर्हि प्रयाज अनुष्ठानस्य मूलं किं? क्रतुः। तर्हि क्रत्वर्थे क्रतुः प्रयोजकः, पुरुषार्थे फलं प्रयोजकः। दर्शपूर्णमासयागं कः करोति? फलं यस्य स्वर्गः अपेक्षितः इति कृत्वा स्वर्गप्राप्त्यर्थं दर्शपूर्णमासयागः भवति। अवगतं वा? तत्र फलमेव अनुष्ठापयति। प्रयोजकत्वं नाम अनुष्ठापकत्वम् इत्यर्थः। समाप्तम्। विधिः यदर्थं यदनुष्ठापयति सः तत्र प्रयोजकः। विधिः यदर्थं यदनुष्ठापयति सः तत्प्रयोजकः। पश्यतु, दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति एकः विधिः अस्ति। किमर्थं किम् अनुष्ठापयति सः विधिः? वदतु, किमर्थं किम् अनुष्ठापयति? मासम् अनुष्ठापयति, अतः सः स्वर्गः अनुष्ठापकः इति उच्यते। अवगतं वा? सः प्रयोजकः इति उच्यते। विधिः यदर्थं यदनुष्ठापयति सः तत्र प्रयोजकः। पश्यतु, दर्शादिविधिः स्वर्गाद्यर्थं दर्शादिकम् अनुष्ठापयति। स्वर्गार्थं दर्शादि, तर्हि स्वर्गादिः दर्शादौ प्रयोजकः इति उच्यते। प्रयाजादिविधिः प्रयाजादीन् दर्शार्थम् अनुष्ठापयति। समिधो यजति इति विधिः प्रयाजम् अनुष्ठापयति। किमर्थं? दर्शपूर्णमासयागार्थम्। अतः दर्शादिः प्रयाजानां प्रयोजकः। दध्यानयनविधिः दध्यानयनम् आमिक्षार्थम् अनुष्ठापयति, न वाजिनार्थम्। आमिक्षार्थं दध्यानयनानुष्ठाने सति वाजिनस्य स्वतःसिद्धत्वात्। अतः आमिक्ष एव दध्यानयने प्रयोजका, न वाजिनं। ह्यः अस्माभिः तप्ते पयसि दध्यानयति इति उदाहरणं दृष्टं किल? सा वैश्वदेवी आमिक्षा इति एकः विधिः। तर्हि दध्यानयनम् इति यः विधिः सः किमर्थं किम् अनुष्ठापयति?
आमिक्षार्थं दध्यानयनं विधत्ते। अवगतं वा? तर्हि न तु वाजिनार्थम्। आमिक्षार्थं दध्यानयनं क्रियते चेत् वाजिनं स्वतः लभ्यते। वाजिनं मम मास्तु इति भवान् चिन्तयति चेदपि तद् आगच्छत्येव। दध्यानयनं तप्ते पयसि दध्यानयनं करोति। वाजिनं मम नापेक्षितम् इति भवान् वदति चेदपि तद् आगच्छत्येव। किन्तु विधिः किमर्थं दध्यानयनं विधत्ते इत्युक्ते आमिक्षार्थम्। अवगतं वा? न वाजिनं அதே தான், திக்காக இருக்குது, லிக்விடாக இருக்குது. ஆமிக்ஷைக்காக தான் விதி வந்து தத்தியானயனத்தை விதிக்கிறது. ஆனால் வாஜினம் சேர்ந்து கிடைக்கும், பை ப்ராடக்ட், ஒன்றும் பண்ண முடியாது. அது வேண்டான்னு நீ சொல்ல முடியாது. ஆனால் விதி வந்து எதுக்காக தத்தியானயனத்தை விதிச்சது? ஆமிக்ஷைக்காக. அடுத்து अतः आमिक्षैव दध्यानयने प्रयोजिका न वाजिनं। पुरोडाशकपालेन तुषान् उपवपति इति तुषोपवापाङ्गत्वेन पुरोडाशकपालं विधीयते। तथापि तुषोपवापः कपालस्य प्रयोजको न भवति। पुरोडाशार्थम् उपात्तेनैव कपालेन तुषोपवापसिद्धेः, किन्तु पुरोडाश एव कपालस्य प्रयोजकः इत्यादि ऊह्यम्। एकः विधिः अस्ति, पुरोडाशकपालेन। पुरोडाशः कपालेषु खलु संस्क्रियते, अष्टाकपालपुरोडाशः इति चिन्तयतु। पुरोडाशस्य पाकः कपालानाम् उपरि भवति। कपालशब्दस्य अर्थः ज्ञायते किल? इदानीं पुरोडाशकपालेन, कपालेन इति तृतीया अस्ति। तुषान् उपवपति। तुषः नाम अवहननं कृत्वा तण्डुलस्वीकरणानन्तरं त्वक् भवति किल, तत् किमिति उच्यते? तुषशब्देन उच्यते। अवगतं वा? उमि। पुरोडाशकपालेन तुषोपवापः कर्तव्यः इति अस्ति। तुषोपवापः नाम उमि इति यः वर्तते, तुषाणां उपवापः नाम दूरीकरणं। तर्हि पुरोडाशकपालम् उपयुज्य तत् कर्तव्यं। पुरोडाशकपालं तर्हि तुषोपवापस्य अङ्गं। किं? पुरोडाशकपालं तुषोपवापस्य अङ्गं, किन्तु प्रयोजकं न। पुरोडाशकपालम् इति पदमस्ति किल, तदेव ज्ञापयति पुरोडाशार्थं यः कपालः, यत् कपालं, कपालशब्दः पुल्लिङ्गो वा न भवतु, न ज्ञायते। कपालं वा कपालः वा अनन्तरं पश्यन्तु। पुरोडाशार्थं यस्य कपालस्य उपयोगो जातः, तेन कपालेन तुषोपवापः कर्तव्यः इत्येव विधिः। अवगतं वा? तर्हि कपालस्य प्रयोजकं किं? पुरोडाशः। तुषोपवापार्थमपि भवति अङ्गम्। अवगतं वा? एवमस्ति। तुषोपवापः, किन्तु पुरोडाश एव कपालस्य प्रयोजकः इत्यादि उक्तम्। समाप्तम्। एकः विचारः अत्र समाप्यते। इतः परं क्रमनिरूपणम् इति एकं प्रकरणम् आरभ्यते। तद् बृहत् प्रकरणमस्ति। श्वः तत् समापयामः। श्वः तेन ग्रन्थः एव समाप्यते प्रायः। अग्रिमपाठे क्रमनिरूपणं कृत्वा समापयामः। सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं।